इत्यादिज्ञानम् नाम इदानीं पञ्चाङ्गं यस्य प्रदेशस्य भवति ततः अस्माकं प्रदेशे तस्य परिवर्तनं सूर्योदयादिभेदेन याः घट्यः इत्यादीनां निर्दिष्टाः ताः अन्यथा भवन्ति प्रदेशभेदे। अतः इदानीम् एतत् पञ्चाङ्गम् उडुपीदेशं केन्द्रीकृत्य उडुपीप्रदेशस्य इदं काशीपञ्चाङ्गम्। तर्हि अस्माभिः यत्पञ्चाङ्गम् आश्रित्य गणना क्रियते अथवा यत्पञ्चाङ्गम् अस्माकं पार्श्वे अस्ति तदस्माकं प्रदेशे किञ्चित् व्यत्यासः भवति। तत् कथं साधनीयम् इति तत् साधनार्थं तथा सुलभमपि नास्ति। यतः पञ्चाङ्गप्रदेशः कः ततः चालनं कर्तव्यम्। चालनार्थं पञ्चाङ्गप्रदेशात् अस्माकं देशः कस्यां दिशि वर्तते, पुनः देशान्तरघटिकाः काः, नाम अस्य देशस्य उदयः तद्देशस्य उदयः एतयोः अन्तरं किम् एतत् सर्वं ज्ञातव्यं भवति। देशान्तरघटिकाः इत्युच्यन्ते। तत्सर्वं यदि अस्ति तानेतोपि शक्यते, अन्यथा यदि सिद्धम् अपिदास्यति करणीयम्। अत्र तु काशीं केन्द्रीकृत्य ग्रन्थः रचितः। इदं पञ्चाङ्गं काशीदेशीयम्। अत्र काशीप्रदेशः केन्द्रमिति प्रकल्प्य ततः पूर्ववर्तिदेशाः परवर्तिदेशाः इति विभागं कृत्वा अक्षांशाः देशान्तरघटिकाश्च निर्दिष्टाः। अतः एतदासीत् मया क्रियते। इदानीं पञ्चाङ्गं प्राचीनमेव, ततः एव चालनं क्रियते। अत्र प्रथमं सायिनरविः नाम अयनांशाः अपेक्षिताः, रविस्फुटः अपेक्षितः, रवेः क्रान्तिः इति उच्यते तदपेक्षते। ततः परं चलबलानि अपेक्ष्यन्ते। चलबलानि नाम अस्माकं देशस्य उदयस्य पुनः निरक्षोदयस्य अन्तरं निरक्षदेशस्य यत्र अक्षांशाः न सन्ति तद्देशोदयस्य अस्माकं प्रदेशस्य उदये विद्यमानान्तरम् इति वक्तुं शक्यते। तत्र परिभाषाः अन्याः सन्ति, सामान्यतया उक्तम्। उदाहरणार्थम् एकः रविस्फुटः स्वीक्रियते अस्मात् पञ्चाङ्गात्। तस्याधीनस्य भवतु इति चालनार्थमेव, उदाहरणार्थमेव। संस्कृतं जानन्ति न? उदाहरणार्थं स्वीक्रियते पञ्चाङ्गम् अन्यत् नास्ति। जुलाई 2020 केवलं पञ्चाङ्गपरिवर्तनम् इत्यतः अस्माभिः समयः नापेक्षते। औदयिकः सूर्यः स्वीक्रियते। उदयकालस्य सूर्यस्फुटः तदर्थः लभ्यते, तदेव स्वीक्रियते। उदयकाले कः रविः? सूर्यस्फुटः। अत्र अयनांशः निर्दिष्टः तेव स्वीक्रियन्ते। अयनांशः अन्याः सन्ति दृक्सिद्धानुगुणं तत्र अयनांशः निर्दिष्टाः 24, 7,
40 एते अंशाः अपेक्षिताः। सायनरविः साध्यः प्रथमम्। यत्र क्रान्तिविचारः, क्रान्तिः नाम एवम् अन्तरमेव, नाडीवृत्तक्रान्तिवृत्तयोः याम्योत्तरम् अन्तरम्। इदानीम् तत्र पूर्वादिः उत्तरा दक्षिणा पश्चिमा, अतः क्रान्तिवृत्तम् नाडीवृत्तम्, एतयोः अन्तरं भवति डिफरेन्स् तत्र, तदेव क्रान्तिः मैक्सिमम् 24 इति 24 डिग्री क्रांति उच्यते। तत्र परिभाषितं नाम क्रांतिः। रविः कुत्र वर्तते तत्र विद्यमानम् अन्तरम्। इदानीं रविः अत्र चेत् एतदन्तरम्, अत्र चेत् एतदन्तरम्। क्रान्तिः यदि उत्तरदिशि रविः वर्तते उत्तराक्रान्तिः, नाम मेषादिषड्राशिषु रविः वर्तते चेत् उत्तराक्रान्तिः, तुलादिषु षट्सु दक्षिणाक्रान्तिः इति संज्ञाः अपेक्षिताः। सायनरविः साध्यः 3, 5, 2, 24 plus 24, 7, 40. Then सायनरविः लब्धः चेत् तस्य क्रान्तिः साध्यः। तदर्थमत्र कोष्ठे तत्साधनार्थम् अन्यप्रकारः अस्ति, अत्र तु कोष्ठकद्वारा 4th पेज् मध्ये अस्ति। 4 पेज् नम्बर् 4 परमाक्रान्तिः 24 डिग्री इति मया उक्तम्, अत्र मतभेदेन 23, 27 दत्तम् क्रान्तिसाधनार्थम्। मेषादिषट्सु राशिषु यदा रविः उत्तराक्रान्तिः अन्यथा दक्षिणाक्रान्तिः लिखितम्। राशयः निर्दिष्टाः एकस्मिन् पार्श्वे, पुनः अग्रे लास्ट् अत्रापि राशयः निर्दिष्टाः, अत्रापि राशयः सन्ति खलु। उपरि अंशाः सन्ति 0 to 30 फस्ट् लैन् अंशाः डिग्री। इदानीं सायनरविः कुत्र वर्तते इति ज्ञातव्यम्। सायनरविः अत्र वर्तते। इदानीं राशिः कः? चतुर्थः राशिः कर्काटकराशौ वर्तते। कर्कराशौ अंशे द्रष्टव्यम्। कर्कराशौ कः अंशः? अत्र अंशः 29। कर्कराशि कुत्र अस्ति? अत्र अस्ति लास्ट्। तत्पुरतः 29 डिग्री मध्ये किमस्ति? 22, 23, 26, 46 अस्ति खलु। 29 अत्र अस्ति, अस्मिन् पार्श्वे अस्ति खलु, इतः स्वीकृतम्। एतेषां राशीनां कर्कराशि खलु, तदेव कर्कराशि अत्र अस्ति। अत्र 29 इत्यस्य अधः 23, 26, 46 इति अस्ति। इदानीम् अस्माकं कुत्र क्रान्तिः अपेक्षते? अत्र विद्यमानरवेः क्रान्तिः 3, 29, 10 नाम न केवलम् अंशादिफलम्, अंशरूपं फलं कलाः सन्ति। यदि 29 रविस्फुटः तर्हि अत्र साक्षात् लभ्यते 30 चेत् नाम चतुर्थराशौ अपि पञ्चमराशौ अपि क्रान्तिः लभ्यते खलु। किन्तु मध्ये कलाः सन्ति, कलादिफलम् अस्ति, तत्र अन्तरम् अस्माभिः आनेतव्यम्।
रवेः क्रान्तिकालः एतेषां राशीनां गन्तव्यम् यतः यदि राशित्रये भवति नाम मिथुनान्ते भवति तर्हि मैक्सिमम् मिथुनान्ते तदेकराशिप्रमादया न्यूनं जातम् इदानीं कर्कराशिः नाम कर्कराशेः अन्ते न मिथुनराशिः कर्कराशेः अन्ते चेत् एवं गन्तव्यं भवति यतः मैक्सिमम् 23 27 स्वीकृतवान् 27 23 27 परमाक्रान्तिः मैक्सिमम् इदानीम् अत्र यदर्शितं खलु अत्र 23 27 इतः वृद्धिः अभ्यासः एव भवेत् इदानीं किञ्चित् दूरं गतवान् 20 भवति न तु 23 अतः एतेषां राशीनाम् अधस्तात् गणना एतेषां राशीनाम् उपरि अंशाः सन्ति तथा गणना कर्तव्या रवेः क्रान्तिकालः रविस्फुटः 32910 विकलाः त्यज्यन्ते चतस्रः विकलाः त्यक्ताः तर्हि 29 मध्ये किमस्ति 29:30 मध्ये अस्ति अतः 330 नाम राशिचतुष्टय इत्यर्थः अथवा राशिस्थाने चत्वारः इति भवन्ति तर्हि 29 24 खलु क्रान्तिः इदानीं 329 सत्यानि खलु 29:30 मध्ये अस्ति कलाः 30 मीन्स् 4 राशिः चत्वारः राशिः तस्य क्रान्तिः अत्र कोष्ठे अस्ति 20 22 29 24 पुनः 329 इत्यस्य कलाः क्रान्तयः 20 22 वर्धितं वा वर्धितं तर्हि उपरि स्थापनीयम् वृद्धिः भवति 329 इत्यस्य क्रान्तिः 20 22 06 पूर्वम् अधिकं भवति अग्रे ह्रासः भवति सम्यक् पश्यामः चेदपि इदानीम् अत्र मिथुनराशिः अत्र कर्कराशिः अत्र मैक्सिमम् इतः ह्रासः तर्हि न्यूनता एव भवति तर्हि एतयोः अन्तरं कर्तव्यं ज्ञातं वा न तज्ज्ञातम् इदानीं क्रान्तिः साध्या सायनरवेः क्रान्तिः कुत्र अस्ति रविः कर्कराशु 29 अंशाः गताः 10 कलाः सन्ति कोष्ठद्वारा किं लभ्यते अस्माकं 329 मध्ये क्रान्तिः का इत्युक्ते कोष्ठे उत्तरमस्ति यदि रविस्फुटः 329 एतत् सर्वं नास्ति तर्हि क्रान्तिः अस्ति खलु अत्र इदानीम् एतेषां राशीनाम् अत्र अधस्तात् एतेषाम् उपरि 2022-6 अस्ति ज्ञातम् इदानीम् अस्माकं किम् अपेक्षते न केवलं 329 इत्यस्य अथवा 330 इत्यस्य कोऽर्थः राशिसङ्ख्या 4 राशि समाप्तः तत्रापि क्रान्तिः लभ्यते कोष्ठे एतयोः मध्ये कियदन्तरम् इति ज्ञातं वा
प्रथम 20, 22, 6, 20, अग्रे 29, 24. अग्रिम नेक्स्ट नेक्स्ट लास्ट लास्ट तत्र अस्ति इदानीं किं तत्र फलभासाधने किं कृतं तथैव अक्षांशाधिकं फलं चेत् तथैव केवलम् अंशे अस्ति कलासु अधिककलासु किमिति ज्ञातव्यम् 33 लेख्यं राशिचतुष्टयमिति लेख्यं ज्ञानार्थम् एवं लिखितम् अनन्तरं क्रियते अत्र 2, 4 अत्र 20, 30 खलु no 12 नमेत अन्तरम् एकांश परिमित देशे एतदन्तरम् अथवा भागे एतदन्तरम् नाम 1 डिग्री अथवा 60 कला तत्र अन्तरं क्रान्तौ 30 ज्ञातम् इदानीं दशकलासु किम् अधिकफलानि 29, 10 प्रविष्टुडे ज्ञातम् तत्र किमिति ज्ञातव्यं तर्हि 10 into 30 divided by 60 फलद्वयं कलाद्वयं तर्हि कलाद्वयम् अत्र ज्ञातम् इदानीं पश्यामः 29, 30 एतयोः अग्रे गमने अत्र क्रान्तौ घ्रासः 29 मध्ये 20, 22 अस्ति अग्रे गच्छति 0 जातम् 09 जातम् तर्हि अग्रे घ्रासः नश्यति तर्हि इदानीं लब्धं किं कुर्मः 20, 22, 06 minus 2 कलाः तर्हि 20, 06 रवेः क्रान्तिः रवेः क्रान्तिः लब्धा ज्ञातं वा प्रथम अंशादिषु क्रांतिः कोष्ठे लभ्यते उभयत्रापि यदि कलादिफलम् अधिकमस्ति तयोः अन्तरं कृत्वा षष्टिकलासु एतदन्तरं चेत् अभीष्टकलासु किमिति त्रैराशिकेन किञ्चित् लभ्यते तत् कदाचित् शोध्यं कदाचित् योग्यं यदि न्यूनांशतः अधिकांशगमने क्रान्तेः वृद्धिः तर्हि योज्यं ह्रासः चेत् शोध्यम् अत्र ह्रासः दृश्यते अतः शोध्यम् इदानीं कुत्र राशौ वर्तते रविः कर्कराशौ मेषादि राशिषट्के उत्तराक्रान्तिः तत्र लिखितं सेकेण्ड् मेषादि च राशौ मे तर्हि उत्तराक्रान्तिः क्रान्तेः दिक् अपेक्षते क्रान्तिः उत्तरदिशि अस्ति नाम उत्तरदिशि रविः वर्तते इत्यर्थः उत्तराक्रान्तिः नाम नाडीवृत्तात् उत्तरदिशि रविः वर्तते किं लिखितं मेषादिचराशं मे अत्र किं लिखितं मेषादि तत्रैव चन्द्रम् अत्र अस्ति खलु अत्रैव अत्रैव अस्ति दक्षिण गोलः उत्तरगोलः न उत्तरायणं दक्षिणायनम् अयनं भिन्नं गोलः भिन्नः अस्य अर्धम् उत्तरे उत्तरस्यां के राशयः दक्षिणस्यां के राशयः अयं तु भिन्नम् तर्हि उत्तराक्रान्तिः
पुनादिराशिशब्दे दक्षिणाक्रान्तिः इति व्यवहारः। नाम क्रान्तिवृत्तं नाडीवृत्तात् उत्तरदिशि वर्तते अथवा नाडीवृत्तात् रविः उत्तरदिशि वर्तते इत्यर्थः। एतावत् दूरे डिग्री कलाः विकलाः क्रान्तिः। एवं क्रान्तिः साधिता। इदानीम् अभीष्टदेशः कः इति निश्चयः न कृतः। कस्मिन् देशे अस्माभिः ज्ञातव्यम्, मातिथ्यादिकं ज्ञातव्यं। तदर्थं कोष्ठे देशाः सन्ति, तान् पश्यामः। तदेकं स्वीकुर्मः। नियरेस्ट् मुम्बै स्ट्रीट् अस्ति चेत् अस्ति अत्र। अस्ति पश्यतु, अत्र अस्ति तदेव पुस्तकं भिन्नतया अस्ति सर्वत्र अस्ति। मुम्बै पश्चिमदेशे खलु, काशीतः पश्चिमदेशे मुम्बै बाम्बे इति वर्तते। अस्ति कुत्र? अस्ति वा? नासिक् मुम्बै। इदं क्रान्तिः साधिता। इतः परं चरफलानि साध्यानि। चरफलानि नाम तत्र अन्तरं किं भवति? निरक्षोदये स्वदेशोदये च विद्यमानम् अन्तरम्। निरक्ष दिवामानस्य अस्माकं दिवामानस्य अन्तरमिति वक्तुं शक्यते। चरफलसाधनम् इति लिखामः। परिभाषा अन्याः सन्ति, इदं परिवर्त्य वक्तुं किञ्चित् कष्टं भवति। स्वदेशक्षितिजस्य निरक्षदेशक्षितिजस्य मध्ये विद्यमानं कालरूपम् अन्तरमिति वक्तव्यम्। इष्टदेशः नासिक्, हिन्दी संस्कृते नास्ति, हिन्दी अक्षांशः देशान्तरघटिका एका घटी घटी 132 पश्चिमदिशि वर्तते देशः काशीतः। इदानीं ग्रीन्विच् इति उच्यते। ततः +530 इत्यादिकं वदन्ति देशान्तरघटिका। अस्माकं तु किमस्ति भारते लङ्कातः तत्र मेरुः उत्तरध्रुवम्। लङ्कोज्जयिनी पुरोपरि कुरुक्षेत्रादेशान् स्पृशत् सूत्रं मेरुगतं लङ्कादेशतः आरभ्य स्ट्रैट् लाइन लङ्का उज्जयिनी कुरुक्षेत्र मेरु एवं या रेखा गता सा रेखा इव भूमध्य रेखा इति उच्यते। सिद्धान्तेषु उज्जयिनी रेखा इति प्रसिद्धिः। ततः अभीष्टदेशः पूर्वदिशि वा पश्चिमदिशि कुत्र वर्तते ज्ञात्वा ततः किञ्चित् चारणं क्रियते स्फटीकरणार्थम्। अत्र तु काशीं केन्द्रीकृत्य
नाम काशी भूमध्यरेखा इति ततः पूर्ववर्तिदेशाः परवर्तिदेशाः इति स्वीकृताः। इतः अस्माभिः चरबलानि आनेतव्यानि। तत्पूर्वं काशीदेशस्य दिवामानं साध्यम्। काशीदेशस्य दिवामानादिकं साध्यम्। तदर्थं सूर्योदयास्तौ अत्र निर्दिष्टौ। दिवामानमपि स्थितिः स्वीकर्तुं शक्यते, प्रायः नास्ति। अभीष्टदिने काशीदेशस्य काश्यां दिवामानं तदर्थं दिवामानं साक्षात् दत्तं तथैव स्वीकर्तव्यम्, अन्यथा सूर्योदयः सूर्यास्तः तयोः अन्तरं कृत्वा कर्तुं शक्यते। किं स्वीकृतं दिनाङ्कः कः? जुलै 4 खलु? जुलै 22 जुलै 22 जुलै 2020। तद्दिने सूर्योदयः 6:40 सूर्योदयः सूर्यास्तः उक्तमस्ति 5:20 सूर्योदयः। दिवामानं साधयितुं शक्यते। 30-20 एवं 20 घटीरूपेण परिवर्तनं क्रियते। 13-20 13-20 6 30-10 34 खलु। अभीष्टदिने काश्याम् अभीष्टदिने काश्यां दिवामानं 34-20 समयस्तु। किं 33 भवति वा? 6 to the 33 33 काश्यां दिवामानं साधितं। ततः परम् अभीष्टदेशस्य दिवामानसाधनार्थमेव चरपदस्य अपेक्षा भवति। चरपलशब्दस्य विघट्यः इत्यर्थः। विघट्य चरपलसाधनं दिवामानसाधनार्थमेव क्रियते। दिवामानार्थं संसाध्य तत्र दिवामानं साध्यते। अत्र चरपराणि इदुक्तम्। कदा चरपराणि सम्भवन्ति? निरक्षदेशे नास्ति। यत्र अक्षांशाः न सन्ति तत्र चरपराणि न भवन्ति। यदा रवेः क्रांतिः
शून्यमिता तदा चरबलानि न भवन्ति। शून्यमिता शून्यम् नाम अक्षांशाभावे चरबलानि न भवन्ति। अक्षांशाभावे क्रान्तिः अस्ति चेदपि चरबलानि न भवन्ति। क्रान्तिः शून्यमिता चेत् चरबलानि न भवन्ति। अक्षांशः अस्ति शून्यमिता क्रान्तिः चेदपि चरबलानि न भवन्ति। यदा क्रान्तिः अक्षांशश्च वर्तते उभयोः यदा अक्षांशः क्रान्तिश्च भवतः तदा एव चरबलानि लभ्यन्ते साधनानि लभ्यन्ते। क्रांतिः अपि भवेत् अक्षांशाः अपि स्युः तदा एव चरबलानि लभ्यन्ते। अत्र एका सारणी अस्ति नेक्स्ट पेज 5th पेज क्रांत्यांश और अक्षांश पर से फलाय कर जानने की सारणी। प्रायः भारतस्य यदपेक्षते तद्दत्तं 6 to 36 पर्यन्तं दत्तं डिग्री अक्षांशः। उपरि अक्षांशाः सन्ति अधः क्रान्त्यांशाः सन्ति लेफ्ट साइड। अत्र क्रान्त्यांशः अत्र क्रान्त्यांशः नेक्स्ट पेज अस्ति। अत्र अक्षांशः 36 डिग्री पर्यन्तं केवलं भारतस्य व्यवस्था उपरि नास्ति। इदानीं किं कर्तव्यम् अस्माकं पार्श्वे अक्षांशः अस्ति क्रान्तिः अस्ति तेन अस्माभिः चरबलानि साध्यानि। क्रांतिः इदानीम् आनीता अक्षांशः लिखितं क्रांतिः लिखितं तदेव उत्तराक्रान्तिः इति लिखितम्। उत्तराक्रान्तिः 20 अंशः 20 कला षड्वी कला 20 षड्विकलाः त्यज्यन्ते 20 डिग्री 20 कलाः अक्षांशः 20 नासिक प्रदेशस्य 02 अत्र कोष्ठे किं किम् अस्ति इति द्रष्टव्यम्। उपरि अक्षांशाः वामपार्श्वे अत्र क्रान्त्यांशः नाम यदि 20 अक्षांशः 20 क्रान्तिः 20 अंशात्मिका क्रान्तिः तर्हि अस्माभिः चरबलानि साक्षात् लभ्यन्ते। ज्ञातम्? अत्र कोष्ठके पश्यामः इदानीं यदि एका क्रान्तिः एकांशपरिमिता क्रान्तिः यदि अक्षांशः षडंशपरिमितः तर्हि अत्र चरबलं लभ्यते साक्षात्। क्वचित् किं भवति इदानीं क्रान्तिः 20-20 इतोपि करादिफलमधिकम् अक्षांशेऽपि करादिफलमधिकम् अस्ति उभयत्र। तर्हि एतत् सर्वं तत्स्थाने साध्यते। इदानीं प्रथमं 20 अंशप्रदेशे क्रान्तिः साध्यते। 20 अंशप्रदेशे चरबलानि साध्यन्ते। 21 डिग्री नाम इदानीं 20 अंशप्रदेशे 20 डिग्री अंशात्मिका क्रान्तिः चेत् अत्र चरबलानि लभ्यन्ते। अस्माकं 20-20 अंशः क्रान्तिः तर्हि तत्स्थाने साध्यते। ज्ञातं वा? तत्स्थले किं
तदेवम् अन्तरं ज्ञात्वा तत् कर्तुं शक्यते। आम्। तर्हि इदानीं यद् अक्षांशः अत्र क्रान्तिः अक्षांशः 20 अंशात्मिका चेत् क्रान्तिः अत्र चरबलानि कुत्र 21 डिग्री अग्रे अस्ति आम्, अग्रे अस्ति। 21 डिग्री चरबलानि विघट्यात्मिकानि एव 21 डिग्री 76, 820, 80, 19, 7, 21. Last 4. 20 डिग्री अक्षांशः उपरि लेफ्ट साइड 21 80, 19. 18 19 खलु आम्। 21 कृते 18 19 करफलानि नाम विघटिकाः पुनः 20 मध्ये 76 खलु तत्र अक्षांशे 76 8 ज्ञातम् आम्। लब्धम् एतदनन्तरम् अत्र 11 अत्र 4 चरबलानि विघटिकात्मकानि इति ज्ञातव्यानि नाम एतदनन्तरं कुत्र एकांशपरिमितदेशे आम्। 60 कलाः तत्र त्यज्यन्ते 4 इत्येव स्वीक्रियते तर्हि 20 किम् ज्ञातम् अत्र कला अस्ति 20 into 4 divided by 60 परिवारम् एकं लभ्यते अलम् इतोपि सूक्ष्मता अपेक्षते कर्तुं शक्यते फलं नाम विघटि अत्र विघटी स्वीकृता खलु अतः विघटी एव लभ्यते यत् किं कर्तव्यम् अत्र योज्यम् 20 डिग्री अक्षांशदेशे विंशति डिग्री पुनः 20 कलाः परिमितक्रान्तौ किं लभ्यते 7608 प्लस 1 7708 किमपि नास्ति तत्र लैन् कन्फ्यूजन् भवति तत्र भवति तावदेव इदानीम् अक्षांशः 20 अंशात्मकः चेत् तत्र क्रान्त्यंशः 20 कलाधिक 20 कलाधिक 20 अंशः चेत् अत्र चरफलानि लब्धानि एतानि चरफलानि ज्ञातम् अस्माकं तु लक्ष्यं किम् अक्षांशहन्यः अग्रे अस्ति इदानीम् अत्रैव किञ्चित् पुनः लिखामि ज्ञातम् 2708 2708 पूर्वं लिखितं सम्यक् अस्ति खलु पूर्वमेव लिखितं तत् समीचीनं भवति इदानीम् अग्रिमं 21 डिग्री 20 डिग्री अक्षांशः परिवर्तते अग्रिमः Hmm. 21 डिग्री मध्ये पश्यतु 21 89 13 खलु
1830 नास्ति 1819 अस्ति कुत्र अस्ति 21 डिग्री अक्षांशे आम् 21 डिग्री क्रांतिः चेत् 84 44 आम् and 1819 84 44 खलु आम् ततः परं 20 मध्ये 80 90 तदेव 80 90 आम् एतयोः अन्तरं कर्तव्यम् अन्तरं क्रियते यदि 24 न 25 अत्र 60 कलासु 4 फलानि चेत् 20 कलासु किमिति तथैव लभ्यते एकम् उत्तरम् 20 into 4 60 एकं फलम् तदस्माभिः अत्र योज्यते नाम 21 परिमित अक्षांशे किं किमिति ज्ञातव्यम् अक्षांशः एकत्र क्रान्तिः अन्यत्र 20 कलात्मक 20 अंशोत्तर 20 कलात्मक क्रान्तौ चरबलानि कानि 80 19 plus 80 19 plus 1 equal to 81 90 ज्ञातम् आम् लब्धम् इदानीं किं किं लब्धम् 20 अक्षांशः चेत् 20 कलाधिक 20 अंशात्मक क्रान्तौ चरबलानि लब्धानि तथैव 21 अक्षांशः चेत् लब्धानि तथैव किन्तु अस्माकम् अक्षांशः अन्यः तन्मध्ये अस्ति 20 21 मध्ये अस्ति तर्हि तयोः अन्तरं दत्वा चरबलयोः अन्तरं दत्वा इष्टदेशे चरबलानि साध्यानि इदानीं 20 अग्रे वर्धनं जातम् 21 डिग्री अक्षांशे 20 डिग्री 20 कलात्मक क्रान्तौ चरबलानि 81 19 खलु 81 19 7708 20 डिग्री अक्षांश क्रांत अंतरम 11 अस्माकं किम् अपेक्षते अत्र पुनः एकमेवान्तरं लभ्यते एकः अंशः इत्यस्य 60 कलाः तत्र 4 विफलानि चेत् अन्तरं 0.2 कृते मनोविंशतिः ततः परम् अक्षांश कला है 2 into 4 divided by 60 कुर्मः चेत् 15 किमपि न लभ्यते तदेव स्वीकर्तुं शक्यते सूक्ष्मतया करणीयम् यदि अपेक्षते तर्हि 2 into 60 divided by 15 8 किम् एतत् विफलानि न तु फलानि फलानि विघट्य विफलानि ततः अन्तरं ज्ञातम् एतत् किं कर्तव्यम् अत्र योज्यम् इदानीं योज्यते यदि अग्रे गणिते प्रायः त्यज्यते ज्ञातं खलु माध्यमः अष्टौ विफलानि इदानीं 20 डिग्री 02 अक्षांशे रवेः क्रान्तिः 20 डिग्री 20 कलाः चेत् क्रान्तौ
चरबलानि 4011 प्लस विफलास्थाने 94 विघट्यः विफल अथवा फलानि चरफलानि इत्येव न ज्ञायते तथा वयं तु 77 मध्ये ऐड 7708 plus 8 60 ಎದೆಯವರು एवं चरबलानि साध्यानि अत्र कोष्ठकद्वयं भवति इति तथा काशीदेशस्य दिवामानं साधितं दिवामानार्थं साध्यम् इदानीम् उत्तराक्रान्ति 77 16 त्यक्तुं शक्यते 77 काशीदेशस्य पञ्चाङ्गप्रदेशस्य दिवामानं लब्धमासीत् 33 यत् लब्धं काशीदेशस्य दिवामानं 3320 दिवामानार्थं कर्तव्यम् 3320 divided by 2 16 vertical अभीष्टदेशस्य अत्र नासिक अत्र तु दिवामानं संसाध्य अर्धं कृतम् अत्र इदानीं चरफलानि सन्ति चरखण्डम् इत्युच्यते दिवामानार्थे संयोज्य नाम दिवामानार्थं साधयित्वा ततः दिवामानं साध्यते दिवामानसाधनं लिखति अत्र यानि चरफलानि लब्धानि तानि रवेः क्रान्तिः उत्तराति पंचदश घटिकासु योज्यानि दक्षिणाक्रान्तिः चेत् तानि शोध्यानि कुत्र पंचदश घटिकासु शोध्यानि घटिकाभ्यः तदा अभीष्टदेशे दिवामानार्थं लभ्यते घटिकाभ्यः शोध्यानि to find शोध्यानि
शोध्यानि तथा न शोध्यानि मैनस् तत्र शोधनं तथा चलफलानि 77 इत्येव स्वीक्रियते 77 विघटिकाः तत्फलानि समाः तदेवं वक्तुं शक्यते 170 एका घटी 17 विघट्य अत्र क्रान्तिः उत्तराक्रान्तिः रवेः उत्तराक्रान्तिः 77 विघटिकाः -60 क्रान्तिः अतः 15 प्लस 1 15 प्लस 16 दिवामानार्धम् दिवामानार्धं द्विगुणितम् अथवा दिवारं योजितम् 34 दिवामानम् काश्य दिवामानार्थं किमासीत् इदानीं पञ्चाङ्गदेशस्य इष्टप्रदेशस्य च 1640 इष्टप्रदेशस्य च दिवामानार्थान्तरम् दिवामानार्थान्तरं कार्यम् दिवामानार्थयोः अन्तरं तत्र किम् अधिकं किं न्यूनमिति दृष्ट्वा तदधिकम् उपरि स्थाप्य काश्यां न पञ्चाङ्गदेशे दिवामानार्थं 16-17 पुत्रनासि प्रदेशे दिवामानार्थम् एतयोः अन्तरं क्रियते 23 विघट्य अत्र एतत् ऋणं न धनम् इत्यम् अग्रे अपेक्षते इदं फलं धनं वा ऋणं नाम अग्रे तिथ्यानिषु पञ्चाङ्गेषु तिथ्यानिषु योज्यं वा शोध्यं भवति इदं फलं तदर्थं पञ्चाङ्गस्थदिनार्धात् पञ्चाङ्गप्रदेशस्य दिनार्धात् इष्टस्थानस्य दिनार्धं न्यूनं चेत् अत्र न्यूनमेव वर्तते ऋणम् इष्टदेशस्य दिवामानार्थं न्यूनं चेत् ऋणं पञ्चाङ्गप्रदेशस्य दिवामानार्थम् इष्टप्रदेशस्य दिवामानार्थम् अधिकं चेत् धनं कर्तव्यं तत्फलं धनं वा ऋणम् पञ्चाङ्गदेशस्य दिवामानार्थात् इष्टप्रदेशस्य दिवामानार्थं न्यूनं चेत् ऋणम् इदं फलं ऋणम्
इदं फलं नाम तत्र किं लभ्यते तत् सर्वत्र न केवलम् एकस्मिन् उदाहरणे अधिकं चेत् धनम् इदं फलं किम् इदानीं -23 भवति अत्रोदाहरणे पञ्चाङ्गदेशस्य दिवामानार्थात् इष्टदेशस्य पञ्चाङ्गदेशस्य दिवामानार्थात् इष्टदेशस्य दिवामानार्थं न्यूनमिति अत्र फलं ऋणं नाम -0023 ज्ञातम् ततः परं देशान्तरसंस्कारः देशान्तरसंस्कारः तत्र देशान्तरघटिकाः दत्ताः कोष्टके कुत्र अस्ति तस्मिन् कोष्टके अस्ति नासिक प्रदेशस्य किं देशान्तरघटिकाः देशान्तरघटिकाः 132 अत्र कथं संस्कारः संस्कारः योज्यं वा वियोज्यम् इति पञ्चाङ्गप्रदेशात् अत्र घटिकाः प्रदेशे कोष्टके लभ्यन्ते घटिकाः लभ्यन्ते पञ्चाङ्गप्रदेशात् इष्टदेशस्य इष्टदेशः पूर्वस्यां वर्तते चेत् पूर्वस्यां चेत् धनं क्रियते देशान्तरघटिकाः योज्याः धनं कर्तव्यम् यदि काशीतः देशान्तरघटिकाः योज्याः पश्चिमदिशि चेत् वियोज्य काशीतः अथवा इष्टदेशात् पराचि यदि पञ्चाङ्गदेशात् इष्टदेशे यदि पूर्वस्यां वर्तते तर्हि देशान्तरघटिकाः योज्याः अन्यथा शोध्याः तर्हि कुत्र योज्यं कुत्र शोध्यं कुत्र एतत् सर्वं कस्मिन् योज्यं यदि पूर्वे अस्ति चेत् योज्यं यदि पश्चिमे अस्ति इष्टदेश यदि काश्य पश्चिमे कुत्र योज्यमिति इदानीं 132 इत्यस्ति कुत्र योजयति अन्या संख्या नास्ति ज्ञातं वा पञ्चाङ्गे इच्छादीनां घटिकाः याः निर्दिष्टाः तत्र योज्याः अथवा वियोज्याः इदानीं पञ्चाङ्गम् अस्माकं प्रदेशे यथा तथा परिवर्तनं क्रियते
यथा भवेत् तथा परिवर्तनं क्रियते। तदर्थं काशी पञ्चाङ्गे अथवा भीष्ट पञ्चाङ्गे नाम पञ्चाङ्गदेशीयः पञ्चाङ्गं यद्देशीयं ततः परिवर्तनार्थं तत्र याः घटिकाः निर्दिष्टाः तत्र एतत् सर्वं योज्यं वा वियोज्यम्। इदानीं काशी पञ्चाङ्गे अद्य अमुकातिथिः 12 घटिका सूर्योदय 12 घटिका पर्यन्तं चतुर्थी तिथिः अस्ति चेत् अत्र एतत् योज्यं वा वियोज्यम् एतदपि एतद्वयमपि तद्वयं नाम अत्र द्विवामानार्धान्तरे धनं ऋणं वा फलं यद्लब्धं तत् पुनः देशान्तरघटिका तदा पञ्चाङ्गम् अस्माकं प्रदेशे अस्मत्प्रदेशे भवति। देशान्तरघटिका तिथि कृते अस्ति तदर्थमपि अस्ति तिथ्यादीनां तिथि वा वासर न भवति तिथि नक्षत्र योग गणना वयं तत् किमर्थं कुर्मः एतत् डैरेक्ट् वयं प्राप्तुं देशान्तरघटिका एतत् कोष्टके उपयुज्य वयं देशान्तरघटिका नाम एतत्तु पूर्वापरदेशान्तरः चारः याम्योत्तर उभयम् याम्योत्तर देशान्तर संस्कारः उभयथा भवति याम्योत्तर पूर्वापरम् इदानीं लङ्कादेशतः अत्र निरक्षदेशः अत्र चेत् साक्षात् याम्योत्तरं क्वचित् अत्र देशः एव इदानीं संस्कारः कर्तव्यः। अत्र किं जायते इदानीम् अत्र पश्चिमदिशि वर्तते तर्हि उदाहरणे पश्चिमदिशि चेत् वियोज्यम् अस्मिन् उदाहरणे नासिक् प्रदेशः काशीतः पश्चिमदिशि वर्तते इति कृत्वा देशान्तरघटिकाः वियोज्य नाम देशान्तरघटिकाः वियोज्य निवामानार्धान्तरे विद्यमानघटिकाः अपि वियोज्याः एकैकस्य योजनापेक्षया एतयोः योगं कृत्वा पुनः वियोगः ज्ञातं तथा कृतम् देशान्तरघटिकाः ऋणसंस्कारः वन् किं देशान्तरघटिकाः 132 ऋणं दिवामानार्धान्तर अन्तरं दिवामानार्धान्तरम् अत्रापि ऋणं खलु ऋणमेव 023 उभयोः अपि शोधनं कर्तव्यं पञ्चाङ्गे नाम तिथ्यादिषु तर्हि एतयोः योगं कृत्वा कर्तुं शक्यते कदाचित् किं भवति यदि कोऽपि अत्र एकः संस्कारः धनात्मकः एकः ऋणात्मकः भवति तर्हि तत्रापि योगं कृत्वा अग्रे किं कर्तव्यं धनं मरणं यदधिकम् अस्ति सामान्यं तत् कर्तुं शक्यते अत्र द्वयोः अपि शोधनं यदि कृत्वा योगं कृत्वा अस्माभिः ज्ञातं ऋणयोः योगः शुद्धसंस्कारः अत्र ऋणमेव शुद्धसंस्कारः एतयोः योगं कृत्वा तत्र ऋणं क्रियते जुलै 22 ज्ञातं 155 एका घटी विघटी
काशी पंचांगे काशी पंचांगे 22 जुलाई 2020 दिनांके पंचांगम तदेव अग्रे वासरस्य सम्बन्धः अस्ति तिथिः सूर्योदयात् तिथेः अवधिः 36:47 द्वितीया तिथि अपेक्षते द्वितीया तिथि नापेक्षते अपेक्षते नक्षत्रम् आश्लेषः नाम तैः सूर्योदयात् नक्षत्रादीनां तिथ्यादीनां समयः एवं दत्तः 38:45 करणं बालाकरणं घटिकाः 8:37 योगः सिद्धियोगः 29:80 एवं सूर्योदयात् तिथ्यादीनाम् अवधिः काश्यां कथमिति निरूपितम् एतत् अस्माकं प्रदेशः नासिक प्रदेशे कथमिति परिवर्तनार्थं संस्कारः कर्तव्यः प्रदानबद्धं किं 155 तद्गणम् सर्वत्र 155 किमर्थं 2 34:52 34 घटिका 52 विघटिका 36 घटिका 50 विघटिका अस्माकं प्रदेशे तिथ्यादीनां परिमाणः एवं भवति प्रमाणम् तर्हि काशी पञ्चाङ्गं परिवर्त्य अस्माकं प्रदेशे आनीतवन्तः तर्हि अस्मिन् दिनाङ्के तत्र नासिक नगरे दिनांके पंचांगं तिथिः 34:52 नक्षत्रं तदेव अस्ति नक्षत्रस्य परिवर्तनं न भवति तिथिः का लिखिता मया द्वितीया आश्लेषा नक्षत्रं 36:50 करणं 6:42 बालवकरणं योगः सिद्धिः 27:23 सिद्धिः एवं पंचांगस्य परिवर्तनं स्थानीय अभीष्टस्थानस्य तिथ्याध्यायनं शक्यते किन्तु अस्माकं तु किमपेक्षते देशान्तरघटिकाः नित्यते तत्र किञ्चित् कष्टं भवति पुनः चरफलानि साधितानि
इदानीं तु अभीष्टप्रदेशस्य देवामानम् आनेतुं कष्टं नास्ति पञ्चाङ्गप्रदेशे देवामानं तत्र लभ्यते पञ्चाङ्गे अभीष्टदेशदेवामानदानार्थं सर्च् कुर्मः चेत् सूर्योस्तकालः उदयकालः लभ्यते ततः देवामानार्थं साधयितुं शक्यते देवामानार्थं पुनः चरबलानि इत्यादि अपेक्षा नास्ति तत्र कष्टं भवति पुनः रवेः क्रान्तिः का इत्यपेक्षते क्रान्तिसाधनं कर्तव्यं यतः धनार्थं न अपेक्षते क्रान्तेः अपेक्षा नास्ति तत्तु चरबलानि सन्ति चेत् तत्र धनार्जनं कर्तव्यमेव तदपि नापेक्षते साक्षात् अभीष्टदेशस्य पञ्चाङ्गदेशस्य देवामानार्थान्तरं पुनः देशान्तरघटिकाः सन्ति चेत् शुभोदयः भवति यत्सर्वं करणीयं नास्ति क्रमेण यथा अस्ति तथा उक्तं मया एवं स्थानीयशिक्षादिकम् आनेतव्यम् ज्ञातं पुनः प्राक्टिस् क्रियते चेत् ज्ञायते तदेव उक्तं भवति इतः साक्षात् पञ्चाङ्गस्थानीय अभीष्टस्थानि दिवामानार्थान्तरं पुनः देशान्तरघटिका यद्वयं लभ्यते साक्षात् पुनः सर्वं करणीयम् अन्ते करणीयं धनं वर्णं तदेव देशान्तरघटिकादानार्थं किं यत्नः करणीयः इति शक्यते न शक्यते एवं चौकम्ब ऋषिकेशपञ्चाङ्गं काशीशापञ्चाङ्गमस्ति एकं पाठार्थं प्रतिवर्षं न स्वीकरोति यत् करणीयं तदेव अन्यत् प्रतिवर्षं नूतनं न संस्कृतं सुमति एतद् अस्ति अनन्तरं काश्यां चौखम्बप्रकाशं तेषामस्ति द्वयोः फेमस् अस्ति